असारे संसारे विषय विषसङ्गाकुलधिया क्षणार्धं क्षेमार्थं पिबत शुकगाथातुलशुधा किमर्थं व्यर्थं भो व्रजत कुपथे कुत्सितकथे परीक्षेत् साक्षिया श्रवणगतमुक्त्युक्तिकथने परीक्षेत् साक्षिया श्रवणगतमुक्त्युक्तिकथने।